नमस्ते प्रिय प्रेक्षकाः। अत्र कल्याणवर्मणा विरचितात् सारावली इति ग्रन्थात् एकोनविंशतितम अध्यायात् समुद्धृतः प्रथमः श्लोकः अहमत्र पठामि। अत्र पञ्चग्रहयोगनिरूपणम् आचार्येण पूर्वं कृतमस्ति। अस्मिन् अध्याये षड्ग्रहयोगनिरूपणमेव आचार्यः विशदीकरोति। भवन्तः शृण्वन्तु। विद्याधनधर्मरतो क्षामः बहुभाषको निकृष्टमतिः एकभवनोपयादैः बुधेन्दु रव्यारगुरुशुक्रैः। अत्र श्लोकस्य अस्य सारांशः अहं वक्तुमारभे, भवन्तः शृण्वन्तु। अत्र षड्ग्रहयोगे चत्वारः शुभग्रहाः द्वौ पापग्रहौ च भवन्ति। अत्र चत्वार शुभग्रहेषु चन्द्रः, चन्द्रपुत्रः, बुधः, आचार्यग्रहौ गुरुशुक्रौ च सन्ति। शुभग्रहाः चत्वारः भवन्ति। पापग्रहयोः मध्ये रविकुजौ च भवतः। अतः द्वौ पापग्रहौ चत्वारः शुभग्रहौ च योगेऽस्मिन् सन्ति। योगेऽस्मिन् जातः नरः कीदृशः भवति? सः विद्याधनधर्मरतः भवति। सः विद्यया धनेन धर्मेण च रतः भवति। अथवा सः विद्यायाः धनस्य धर्मस्य च सम्पादने रतः अस्ति, तत्परोऽस्ति इत्यर्थः। धनार्जने, विद्यायाः आर्जने, धार्मिकतायां च सः निरतः अस्ति, तत्परः अस्ति इत्यर्थः। पुनः सः क्षामः भवति। सः नाशोन्मुखावस्थायां प्राप्नोति च। क्षामः इत्यस्य क्षययुक्तः भवति इत्यर्थः। पुनः सः बहुभाषकः भवति। सः बहुभाषते इति बहुभाषकः। सः वाचाडः भवति। पुनः सः निकृष्टमतिः भवति। निकृष्टमतिः यस्य सः, अस्य मतिः निकृष्टा भवति। सः दुष्टमनस्कः भवति इत्यर्थः। अतः योगेऽस्मिन् जातस्य नरस्य समीचीनत्वम् असमीचीनत्वं च श्लोकेऽस्मिन् द्रष्टुं शक्यते। धन्यवादः।